हेलो फ्रेंड्स, वेलकम टू लेट्स रिवाइज विथ मी चैनल। आज हम चरक संहिता के सूत्र सान के श्लोक रिसाइट करेंगे। चरक सूत्र सान 13वां अध्याय स्नेहाध्याय। स्नेह प्रकार सर्पिस्तैलं वसामज्जा सर्वस्नेहोत्तमा मतः एषु चैवोत्तमं सर्पिः संस्कारस्य अनुवर्तनात्। घृतगुण घृतं पित्तानिलहरं रसशुक्रोजसाहितं निर्वापणं मृदुकरं स्वरवर्णप्रसादनं। तैलगुण मारुतघ्नं न च श्लेष्मवर्धनं बलवर्धनं त्वच्चम उष्णं स्थिरकरं तैलं योनिविशोधनं। वसागुण विद्धभग्नहतभ्रष्टयोनि कर्णशिरोरुजि पौरुष उपचये स्नेहे व्यायामे चेष्यते वसा। मज्जागुण बलशुक्ररसश्लेष्म मेदो मज्जाविवर्धनः मज्जा विशेषतोऽस्थानां च बलकृत स्नेहनेहितः। स्नेह अनुपान जलम उष्णं घृतं पेयं युषस्तैले अनुशस्यते वसामज्जोस्तु मंडस्यात् सर्वेषु उष्णमथाम्बुवाम्। अस्निग्ध व्यक्ति की लक्षणें देखेंगे। पुरुषं ग्रथितं वृक्षं वायुर्प्रगुणो मृदुः पक्ताखरत्वं रौक्ष्यं च गात्रस्य अस्निग्धलक्षणं। सम्यक स्निग्ध व्यक्ति की लक्षणें वातानुलोम्यं दीप्तो वग्निवर्चः स्निग्धं सहतं मार्दवं स्निग्धता च अंगे स्निग्धानाम् उपजायते। अतिस्निग्ध व्यक्ति की लक्षणें पाण्डुतागभ्रवं जाड्यं पुरुषस्य अविपक्वता तन्द्रि अरुचि उत्क्लेशः स्याद् अतिस्निग्धलक्षणम्। चरक सूत्रस्थान 14 स्वेदाध्याय स्वेदन लाभ स्नेहपूर्वं प्रयुक्तेन स्वेदेनावजिते अनिले पुरीशमुत्ररेतांसि न सज्जन्ति कथञ्चन शुष्कान्यापि हि काष्ठानि स्नेहस्वेदोपपादनैः नमयन्ति यथा न्यायं किं पुनर्जीवितो नरान्। 13 साग्निस्वेद शङ्करप्रस्तरो नाडी परिषेको अवगाहनं जेन्ताको अश्मघनः कर्षुः कूटीभूकुम्भिकैव च कूपो होलाक इत्येते स्वेदयन्ति त्रयोदश तान् यथावत् प्रवक्ष्यामि सर्वानेवानुपूर्वशः। निराग्निस्वेद व्यायाम उष्णसदनं गुरुप्रावरणं क्षुधा बहुपानं भयक्रोध उपनाह आहव आतपा स्वेदयन्ति दशैतानि नरम अग्निगुणारुते। चरक सूत्रस्थान 15 उपकल्पनीय अध्याय संशोधन लाभ मलापहं रोगहरं बलवर्णप्रसादनं पीत्वा संशोधनं सम्यक् आयुषा युज्यते चिरम्। चरक सूत्रस्थान 16 चिकित्सा प्रभृति अध्याय संशोधन निर्देश अविपाको अरुचिः स्थौल्यं पाण्डुतागभ्रवं क्लमः पीडकाकोठकण्डूनां सम्भवो अरतिरेव च आलस्य श्रमदौर्बल्यं दौर्गन्ध्यम् अवसादकः श्लेष्मपित्तसमुत्क्लेशो निद्रानाशो अतिनिद्रता तन्द्राक्लैब्यम् अबुद्धित्वम् अशस्तस्वप्नदर्शनम् बलवर्णप्रणाशश्च तृप्यतो बृहणैरपि बहुदोषस्य लिङ्गानि तस्मै संशोधनं हितम् ऊर्ध्वं चैवानुलोमं च यथा दोषं यथा बलम्। संशोधन लाभ एवं विशुद्धकोष्ठस्य कायाग्नि अभिवर्धते व्याधयश्च उपशामन्ति प्रकृतिश्च अनुवर्तते इन्द्रियाणि मनोबुद्धिर्वर्णश्चास्य प्रसीदति बलं पुष्टिरपत्यं च वृषता चास्य जायते जरां कृच्छ्रेण लभते चिरं जीवत्यनामयः तस्मात् संशोधनं काले युक्तियुक्तं पिबेन्नरः। संशोधन में चिकित्सका महत्व दोषाः कदाचित् कुप्यन्ति जीतालङ्घनपाचनैः जीताः संशोधनर्येतुं न तेषां पुनरुद्भवः दोषानां च द्रुमाणां च मूले अनुपहते सति रोगानां प्रसवानां च गतानाम् अगति ध्रुवा। स्वभाव परम्परा
जायन्ते हेतुवैषम्याद् विषमादेहधातवः हेतुसाम्यात् समास्तेषां स्वभावो परमः सदा प्रवृत्तिहेतुभावानां न निरोधेऽस्ति कारणं केचित् तत्रापि मन्यन्ते हेतुहेतोरवर्तनं चिकित्सा विवेचन याभिः क्रियाभिः जायन्ते शरीरे धातवः समाः या सा चिकित्सा विकाराणां कर्म तद्भिषजां स्मृतं कथं शरीरे धातूनां वैषम्यं न भवेत् इति समानां च अनुबन्धः स्यात् इत्यर्थः क्रियते क्रियाः त्यागाद् विषमहेतूनां समानां च उपसेवनात् विषमानानुबध्नन्ति जायन्ते धातवः समाः चरकसूत्र 17 कियंतो शिरसी अध्याय शिर व्याख्या प्राणाः भ्रूतां यत्र श्रितः सर्वेन्द्रियाणि च यदुत्तमाङ्गम् अङ्गानां शिरस्तद् इति विधीयते दोषवृद्धिक्षये दोषाः प्रवृद्धा स्वलिङ्गं दर्शयति यथा बलं क्षीणा जहति लिङ्गं स्वं समा स्वं कर्म कुर्वते ओजलक्षणे हृदि तिष्ठति यच्छुद्धं रक्तमीषत्सपीतकम् ओजः शरीरे सङ्ख्यातं तन्नाशाना विनश्यति ओजुत्पत्ति प्रथमं जायते योजः शरीरेऽस्मिन् शरीरिणां सर्पिवर्णं मधुरसं लाजगन्धि प्रजायते क्षयाची सामान्य कारणे व्यायामो अनशनं चिंता वृक्षाल्प प्रमिताशनं वातातपोभयं शोको वृक्षपानं प्रजागरः कफशोणितशुक्राणां मलानां च अतिवर्तनं कालो भूतपघातस्य ज्ञातव्याक्षयहेतवः दोषगति क्षयस्थानं च वृद्धिश्च दोषानां त्रिविधा गतिः ऊर्ध्वश्च अधश्च तिर्यकश्च विज्ञेया त्रिविधा च परा कोष्ठशाखा मर्मास्ति सन्धिषु इत्युक्ता विधिभेदेन दोषानां त्रिविधा गतिः पित्त प्रकृत आणि वैकृत गती पित्तादेवोष्मनः पक्ति नराणाम् उपजायते तच्च पित्तं प्रकुपितं विकारान् कुरुते बहून् कफ प्राकृत आणि वैकृत गती प्राकृतस्तु बलं श्लेष्मा विकृतो मल उच्यते स चैवोजः स्मृतः काये च सपात्मोपदिश्यते वात प्राकृत व वैकृत सर्वा हि चेष्टा वातेन स प्राणः प्राणिनां स्मृतः तैनेव रोगा जायन्ते तेन चैवोपरुध्यते चरकसूत्र 18 त्रिशोथी अध्याय असंख्य रोगांचे वर्गीकरण त एव परिसंख्येया भिद्यमाना भवन्ति हि रुजावर्णसमुत्थान स्थानसंस्थाननामभिः व्यवस्थाकरणं तेषा यथा स्थूलेषु संग्रह तथा प्रकृतिसामान्यं विकारेषु उपदिश्यते सर्व रोगांचे नामकरण होऊ शकते विकारनामा अकुशलो न जिर्यान कदाचन न हि सर्वविकाराणां नामतो अस्ति ध्रुवा स्थितिः स एव कुपितो दोषः समुत्थानविशेषतः स्थानान्तर्गतश्चैव जनयत्यामयान् बहून् तस्माद्विकारप्रकृतिरधिष्ठानान्तराणि च समुत्थानविशेषांश्च ज्ञात्वा कर्म समाचरेत् यो ह्यत्रितयं ज्ञात्वा कर्मण्यारभते भिषक् ज्ञानपूर्वं यथा न्यायं स कर्मसु न मुह्यति चरकसूत्र 19 अष्टोदरी अध्याय निजविकार दोषजन्यत्व सर्व एव निजा विकारा नान्यत्र वातपित्तकफेभ्यो निवर्तन्ते यथा हि शकुनीः सर्वं दिवसमपि परिपतनं स्वां छाया नातिवर्तन्ते तथा स्वधातु वैषम्यनिमित्ताः सर्वे विकारा वातपित्तकफान्नाति वर्तन्ते वातपित्तश्लेष्माणां पुनः स्थानसंस्थानप्रकृतिविशेषान् अभिसमीक्ष्य तदात्मकानपि च सर्वविकारांस्तान् एव उपदिशन्ति बुद्धिमन्तः निज आगन्तुक रोग पृथकत्व स्वधातु वैषम्य निमित्त जाये विकार संघा बहवः शरीरे न ते पृथक पित्तकफानिलेभ्यो आगन्त्वस्त्वेव ततो विशिष्टा चरकसूत्र 20
महारोगाध्याय रोगप्रकार चत्वारो रोगा भवन्ति आगन्तु वातपित्तश्लेष्मणनिमित्ताः तेषां चतुर्णाम् अपि रोगाणां रोगत्वम् एकविधं भवति ऋक्सामान्यात् द्विविधा पुनः प्रकृतिरेषाम् आगन्तु निजविभागात् द्विविधं चैव अधिष्ठानं मनः शरीरविशेषात् विकाराः पुनः अपरिसङ्ख्येया प्रकृति अधिष्ठानलिङ्ग आयतन विकल्पविशेष अपरिसङ्ख्येयत्वात् निज आगन्तु रोगकारण मुखानितु खलु आगन्तु नखदशन पतन अभिचार अभिशाप अभिषंघ अभिघात व्यधन बंधन वेष्टन पीडन रज्जुदहन शस्त्राशन भूतो उपसर्गाणि निजस्य तु मुखं वातपित्तश्लेष्मणां वैषम्यं द्वयस्तु खलु आगन्तनिजयोः प्रेरणाम् असात्मेन्द्रियार्थसंयोगः प्रज्ञापराधः परिणामश्चेति। रोग और औषध ज्ञान का उपयोग। रोगम आदौ परीक्षे ततोऽनन्तरम् औषधं ततः कर्मभिषक् पश्चात् ज्ञानपूर्वं समाचरेत्। यस्तु रोगं विज्ञाय कर्मण्यारभते भिषक् अपि औषधविज्ञानज्ञातस्य सिद्धिर्यदृच्छया। यस्तु रोगं विशेषज्ञः सर्वभैषजको विदः देशकालप्रमाणज्ञातस्य सिद्धिरसंशयम्। चरक सूत्र स्थान 21 अष्टोनिंदित अध्याय निंदायोग्य पुरुष इह खलु शरीरम् अधिकृत्यो पुरुषा निंदिता भवति तद्यथा अतिदीर्घश्च अतिरस्वश्च अतिलोमाच अलोमाच अतिकृष्णश्च अतिगौरश्च अतिस्थूलश्च अतिकृशश्चेति। अतिस्थूलता दोष तत्र अतिस्थूलकृशयो भूयः एव अपरे निंदिता विशेषा भवन्ति। अतिस्थूलस्य तावदायुषोर्हासः जवोपरोधः कृच्छव्यवायता दौर्गन्ध्यं स्वेदाबाधः क्षुद् अतिमात्रं पिपासा अतियोगश्चेति भवन्ते अष्टदोषाः। तद् अतिस्थौल्यम् अतिसम्पूर्णात् गुरु मधुर शीत स्निग्ध उपयोगात् अव्यायामात् अव्यवायात् दिवास्वाप्नात् हर्षनित्यत्वात् अचिन्तनत्वात् बीजस्वभावात् च उपजायते। तस्य ह्यत् अतिमात्रा स्नेहः मेदस्विनो मेद एव उपचयिते न तथेतरे धातवः। तस्मात् आयुषोर्हासः शैथिल्यात् सौकुमार्यात् गुरुत्वाच्च मेदसो जवोपरोधः शुक्रबहुत्वात् मेदसान् आवृत्तमार्गत्वाच्च कृच्छ्रव्यवायता दौर्बल्यं असमत्वात् धातूनां दौर्गन्ध्यं मेदोदोषान् मेदसः स्वभावात् स्वेदनात्वच्च मेदसः श्लेष्मसंसर्गात् द्विषन्दत्वात् गुरुत्वात् व्यायाम असहत्वाच्च स्वेदाबाधः तीक्ष्ण अग्नित्वात् प्रभुतकोष्ठवायुत्वाच्च क्षुद् अतिमात्रं पिपासा अतियोगश्चेति। स्थूलकृश चिकित्सा सिद्धांत सततं व्यथिता वेदान् अतिस्थूलकृशौ नरो सततं चौपचार्यो हि कर्शनै बृहनैरपि समसंहनन् प्रशस्त व्यक्ति सममांसप्रमाणस्तु समसंहो न नरः दृढेन्द्रियविकाराणां न बलेनाभिभूयते क्षुत्पिपासा आतपसः शीतव्यायामसंसः समपक्ता समजरः सममांसचयो मतः। निद्रा यदा तु मनसि क्लान्ते कर्मात्मानः क्लमान्विता विषयेभ्यो निवर्तन्ते तदा स्वपितिमानवः। युक्ता निद्रा सैव युक्ता पुनर्युक्ते निद्रा देहं सुखायुषा पुरुषं योगिनं सिद्ध्या सत्या बुद्धिरिवागता। रात्रि जागरण और देवास्वाप परिणाम। रात्रौ जागरणं वृक्षं स्निग्धं प्रस्वपनं दिवा वृक्षम् अनभिष्यन्ति त्वासिनं प्रचलायितं। निद्रा प्रकार तमोभवा श्लेष्मसमुद्भवा च मनशरीरसंभवा आगन्तुकी व्याध्यानुवर्तिनी च रात्रि स्वभाव प्रभावा च निद्रा। रात्रि स्वभाव प्रभावा मता या तां भूतदात्री प्रवदन्ति तज्ञाः तमोभवा माहुरस्य च मूलं शेषा पुनर्व्याधिषु निर्दिश्यते। चरक सूत्रस्थान 22 लंघन बृहणी अध्याय लंघनादि परिभाषा यत्किंचित् लाघवकरं देहे तद्लङ्घनं स्मृतं बृहत्वं यच्छरीरस्य जनयेत् तच्च बृहणं रक्षं खरत्वं वैशद्यं यत्कुर्यात् तद्धिरुक्षणं स्नेहनं स्नेहविच्छन्दं माधवं क्लेदकारकं
स्तम्भगौरवशीतघ्नं स्वेदनं स्वेदकारकं स्तम्भनं स्तम्भयति यत् गतिमन्तं चलं ध्रुवं. लंघन द्रव्यगुण. लघु उष्ण तीक्ष्ण विशद रुक्ष सूक्ष्म खरं सरं कठिनं चैव यद्द्रव्यं प्रायत् लंघनं स्मृतं. बृहन् द्रव्यगुण. गुरुशीत मृदु स्निग्ध बहलं स्थूलम् अपि छिलं प्रायो मन्दं स्थिरं श्लक्ष्णं द्रव्यं बृहणम् उच्यते. रुक्षं द्रव्यगुण. रुक्षं लघु खरं तीक्ष्णम् उष्णं स्थिरपिच्छलं प्रायशः कठिनं चैव यत् द्रव्यं तद्धि रुक्षणम्. स्वेदं द्रव्यगुण. उष्णं तीक्ष्णं सरं स्निग्धं रुक्षं सूक्ष्मं द्रवं स्थिरं द्रव्यं गुरुं च यत् प्रायत् तद्धि स्वेदनम् उच्यते. स्नेहं द्रव्यगुण. द्रवं सूक्ष्मं सरं स्निग्धं पिच्छलं गुरुपिशीतलं प्रायो मंद गुरु मृदु च यद् द्रव्यं तत् स्नेहनमतं. स्तंभन द्रव्यगुण. शीतं मंदं मृदु श्लक्ष्णं रुक्षं सूक्ष्मं द्रवं स्थिरं यद्द्रव्यं लघु च उद्दिष्टं प्रायत् तत् स्तंभनं स्मृतं. दशविध लंघन प्रकार. चतुष्प्रकारा संशुद्धि पिपासा मारुतातपो पाचन्नान्योपवासश्च व्यायामश्चेति लंघनम्. शोधनद्वारे लंघनीय व्यक्ति. प्रभूतश्लेष्मपित्तास्त्रमलाः संसृष्टमारुताः बृहच्छरीरा बलिनो लंघनीया विशुद्धिः. पाचनद्वारा लंघनीय व्यक्ति. येषां मध्यबलारोगाः कफपित्तसमुत्थिताः वम्य अतिसारहृद्रोग विसुच्च अलसकज्वराः विबन्धगौरवोद्गार उल्लासारोचकादयः पाचनस्थान विषक्प्राज्ञः प्रायणात् उपचारयेत्. पिपासा और उपवास द्वारा लंघनीय व्यक्ति. एत एव यथोद्दिष्टा येषाम् अल्पबलागदाः पिपासानिग्रहस्तेषाम् उपवासश्च ताञ्जयेत्. व्यायाम द्वारे लंघनीय व्यक्ति. रोगाञ्जयन् येन मध्यबलान् व्यायाम आतपमारुतैः बलिनां किं पुनरेषां रोगाणाम् अपरं बलम्. लंघनकाल. त्वग्दोषीणां प्रमीढानां स्निग्ध अभिषन्दब्रूहीणां शिशिरे लंघनं शस्तमपि वातविकाराणां. चरक सूत्रस्थान 23. संतर्पणीयमध्ये. संतर्पणजन्य रोग. प्रमेह पीडका कोठकंडुपांडु आमयज्वराः कुष्ठन्नान्य अमुप्रदोषाश्च मूत्रकृच्छ अरोचकः तन्द्राक्लैब्यम् अतिस्थौल्यम् आलस्यं गुरुगात्रता इन्द्रियस्रोतसां लेपो बुद्धे मोहप्रमीलकः शोफाश्चैव विधाश्चान्ये शीघ्रं प्रतिकुर्वतः. उपतर्पणजन्य रोग. देहाग्निबलवर्णोजः शुक्रमांसपरीक्षयः ज्वरकाशानुबन्धश्च पार्श्वशूल अरोचकः श्रोत्रदौर्बल्य उन्मादः प्रलापो हृदयव्यथा विण्मूत्रसंग्रहशूलं जङ्घो उरुत्रिकसंशयम् पर्वास्तिभेदो सन्धिभेदश्च ये चान्ये वातजागदाः उद्भवातादयः सर्वे जायन्ते ते अपतर्पणात्. चरक सूत्र 24. विधिशोणित्याध्याय. रक्तदुष्टिजन्य रोग. तथा शोणितजा रोगाः प्रजायन्ते पृथग्विधाः मुखपाको अक्षिरागश्च पूतिघ्राण आस्यगन्धितः गुल्मो उपकुशविसर्प रक्तपित्तप्रमीलकाः विद्रति रक्तमेहश्च प्रदरो वातशोणितं वैवर्ण्यम् अग्निसादश्च पिपासा गुरुगात्रता सन्तापश्चातिदौर्बल्यम् अरुचिः शिरसश्च रूपः विधाश्चान्यपानस्य तिक्तो अम्लद्गिरणकलमः क्रोधप्रचुरिता बुद्धेः सम्मोहो लवणास्यता स्वेदः शरीरदौर्गन्ध्यं मदः कम्पः स्वरक्षयः तन्द्रानिद्रातियोगश्च तमश्च अतिदर्शनम्. कंटु उरु कोठपीडका कुष्ठचर्मदलादलय विकारा सर्व एव एते विज्ञेया शोणिताश्रयः. रक्तरोग चिकित्सा सूत्र. कुर्यात् शोणितरोगेषु रक्तपित्तं हरिं क्रियां विरेकम् उपवासं च श्रावणं शोणितस्य च. वातति रोग. दूषित रक्तलक्षणे. अरुणाभं भवेद् वाताद् विशदं फेनिलं तनुः पित्तात् पीतासितं रक्तं स्याद् औष्ण्यात् चिरेण च इषत्पाण्डुकफादुष्टं पिच्छलं तन्तुमद्घनं संसृष्टलिङ्गं संसर्गात् त्रिलिङ्गं सन्निपातिकम्. शुद्धरक्षलक्षणे. तपनीयेन्द्रगोपाभं पद्मालक्तकसन्निभं गुञ्जाफलसवर्णं च विशुद्धं विद्धिशोणितं. शुद्धरक्तयुक्तपुरुष. प्रसन्नवर्णेन्द्रिय इन्द्रियार्थं निच्छत्तमव्याहतपद्रुवेगं सुखान्वितं पुष्टिबलोपपन्नं विशुद्धरक्तं पुरुषं वदन्ति. चरक सूत्रस्थान 25. यजपुरुषीय अध्याय. पुनर्वसु आत्रेयमत्. येषामेव हि भावानां सम्पत्सञ्जयेन्नरं तेषामेव विपद्व्याधि विविधान् समुदीरयेत्. हितकर आहार. पुनर्वसु आत्रेय.
हिताहारोपयोग एक एव पुरुषवृद्धिकरो भवति, अहिताहारोपयोग पुनर्व्याधिनिमित्तमिति। समांश्चैव शरीरधातून् प्रकृतौ स्थापयति, विषमांश्च समीकरोति इत्येतद्विधविद्धिः। विपरीतं तु अहितम् इति इत्येतद्विध अहितं लक्षणम् अनुपवादं भवति। हिततमद्रव्य लोहितशालेः शुकधान्यानां मुदगः शमिधान्यानाम् आन्तरिक्ष उदकानां सैन्धवलवनानां जीवन्तिशाकशाकानाम् ऐणेयमृगमासानां लावः पक्षिणां गोधाबिलेशयानां रोहितो मत्स्यानां गव्यसर्पिसर्पिषां गोक्षीरक्षीराणां तिलतैलस्थावरजातानां स्नेहानां वराहवसा आणुपमृगवसानां चुलुकिवसा मत्स्यवसानां पाकहंसवसा जलचरविहङ्गवसानां कुक्कुटवसा विष्किरशकुनिवसानां अजामेध शाखामेधसां शृङ्गवरकन्दानां मृद्विकाफलानां शर्करा इक्षुविकाराणाम् अहिततन्त्रमव्य यवकः शुकधान्यानां माषः शमिधान्यानां वर्षानादि उदकानाम् ऊषरलवनानां सर्षपशाकशाकानां गोमांसमृगमांसानां काणकपोतपक्षिणां भेको बिलेशयानां चिलचीमो मत्स्यानाम् आविकं सर्पिसर्पिषाम् अविक्षीरक्षीराणां कुसुम्बस्नेहस्थावरस्नेहानां माहिषवसा अनुपमृगवसानां कुम्भीरवसा मत्स्यवसानां काकमुद्गवसा जलचरविहङ्गवसानां चटकवसा विष्किरशकुनिवसानां हस्तिमेधः शाखामेधसां निकुचफलानाम् आलुककन्दानां पाणित इक्षुविकाराणाम्। पथ्य और अपथ्य की परिभाषा। पथ्यम पथो अनपेतम यदच्चोक्तम मनसः प्रियम यच्च अप्रियम अपथ्यम च नियतम तन्न लक्षयेत्। मात्रा काल क्रिया भूमि देह दोष गुणांतरम प्राप्य तद्विधि दृश्यन्ते ते ते भावास्तथा तथा। तस्मात् स्वभावो निर्दिष्ट तथा मात्रादिराश्रयः तदपेक्षो भयं कर्म प्रयोज्यं सिद्धिर्मिच्छता। आसवगुण मनश्शरीराग्निबलप्रदानाम् अस्वप्नशोक अरुचिनाशनानां संहर्षणानां प्रवरासनानाम् अशीतिरुक्ता चतुरुक्तरेषा। आसव व्याख्या। एषानाम् आसवानाम् आसुतत्वात् आसवसंज्ञा। चरक सूत्र 26 आत्रेय भद्रकाप्य अध्याय। द्रव्य कार्य प्रकार। न तु केवलं गुणप्रभावात् एव द्रव्याणि कार्मुकानि भवन्ति। द्रव्याणि हि द्रव्यप्रभावात् गुणप्रभावात् द्रव्यगुणप्रभावाच्च तस्मिन् तस्मिन् काले तस्मिन् तत्तदधिकरणम् आसाद्य तां तां च युक्तिम् अर्थं च तम् अभिप्रेत्य यत् कुर्वन्ति तत् कर्म येन कुर्वन्ति तद्वीर्यं यत्र कुर्वन्ति तद् अधिकरणं यदा कुर्वन्ति तत् स काल यथा कुर्वन्ति स उपायः यत् साधयन्ति तत् फलम्। गुण का आधार रस न होके द्रव्य है। गुणाश्रयाः न उक्ता तस्मात् स गुणाद् भिषकः विद्यात् द्रव्यगुणान् कर्तुर अभिप्राया पृथग्विधाः। ग्रंथ आश्रय अभिप्राय अलग अलग हो सकते हैं। अतश्च प्रकृतं बुद्ध्वा देशु कालान्तराणि च तंत्र कर्तुम् अभिप्राया न पायांश्च अर्थमादिशेत्। विपाक कार्यम्। शुक्रः बद्धमिन्मूत्रो विपाको वातलः कटुः मधुरः सृष्टविन्मूत्रो विपाकः कफशुक्रलः पित्तकृतसृष्टविन्मूत्र पाकोम्ल शुक्रणांशनः तेषां गुरु स्यान्मधुरः कटुक आम्लो अतो अन्यथा। रस विपाक वीर्यज्ञान। रसो निपाते द्रव्याणां विपाकः कर्मनिष्ठया वीर्यं यावत् अधिवासात् निपाताश्च उपलभ्यते। वैरोधिक परिभाषा। देह धातु प्रत्ययनिक भूतानि द्रव्याणि देह धातु विरोधिक आपद्यन्ते परस्पर गुण विरुद्धानि कानिचित् संयोगात् संस्कारात् अपराणि देशकाल मात्रादिश्च अपराणि तथा स्वभाव अपराणि। विरोधी आहार लक्षण। यत्किंचित् दोषम् उत्क्लेश्य न निर्हरति कायतः आहारजातं तत्सर्वम् अहिताम् उपपद्यते। चरक सूत्र 27 अन्नपान विधि अध्याय। अनुपान। यद आहार गुणैः पानं विपरीतं तदिष्यते अन्न अनुपानं धातूनां दुष्टं यन्न विरोधि च।
चरक सूत्र स्थान 28 विविधा शीतपीतीय अध्याय रस प्रदोषज रोग अश्रद्धा च अरुचि च आस्य वैरस्य अरसज्ञता रिल्लासो गभ्रमं तन्द्रा सांगमर्दो स्तमः पाण्डित्वं स्रोतसारोधः क्लैब्यं साधकृशाङ्गता नाशो अग्ने यथा कालं वलयः फलितानि च रक्तप्रदोषज रोग कुष्ठविसर्पपीडिका रक्तपित्तम् अश्रुग्धरः उदमाढ्राश्च पाकश्च प्लीहा गुल्मोथ विद्रति नीलिका कामलाव्यङ्ग पिप्लस्वस्तिलकालका दद्रुश्चर्मदलं श्रित्रं पामाकोठास्त्रमण्डलं मांसप्रदोषज्रोग अधिमांसार्बुदकीलं गलचालुकशुण्डिके पुत्तिमांसाल्जि गण्डगण्डमालोपजीविका मेधप्रदोषज्रोग निन्दितानि प्रमेहानां पूर्वरूपाणि यानि च अस्थिप्रदोषज्रोग अद्यस्तिदन्तो दन्तास्ति भेदशूलं विवर्णता केशलोमनखश्मश्रु दोषाश्च अस्थिप्रदोषज मज्जाप्रदोषज्रोग ऋकुपर्वणां भ्रमो मूर्छा दर्शनं तमसस्तथा अरुंशास्तुल्मूलानां पर्वजानां च दर्शनं शुक्रप्रदोषज्रोग शुक्रस्य दोषात् क्लैब्यम् अहर्षणं रोगी वा मज्जाप्रदोषज्रोग ऋकुपर्वाणां भ्रमो मूर्छा दर्शनं तमसस्तथा अरुंशास्तुल्मूलानां पर्वजानां च दर्शनं शुक्रप्रदोषज्रोग शुक्रस्य दोषात् क्लैब्यम् अहर्षणं रोगी वा क्लिबम् अल्पायुर्विरूपं वा प्रजायते रचाश्च जायते गर्भः पतति प्रस्त्रव्यत्यपि शुक्रं हि दुष्टं स अपत्यं सदारं बाधते नराणि दोष कोष्ठातून शाखा जाने के रीजन व्यायामात् उष्मनस्तैक्ष्ण्यात् अहितस्य अनवचरणात् कोष्ठशाखा मला यान्ति द्रुतत्वात् मारुतस्य च दोष शाखा से कोष्ठ में आने की रीजन वृद्ध्या विषन्दत्वात् पाकात् स्रोतोमुख विशोधनात् शाखा मुक्त्वा मलहा कोष्ठम यान्ति वायोश्च निग्रहत् अज्ञातवश कुमार्ग वैद्य के पास जाना यानी कुमार्ग की तरफ जाना सुखार्था सर्वभूतानां मतः सर्वप्रवृत्तयः ज्ञान अज्ञान विशेषास्तु मार्ग प्रयुक्त है परीक्षक विद्वान और सामान्य लोग हितम एवं अनुरुध्यन्ते परीक्षकाः रजो मोहावृतात्मानः प्रियमेव तु लौकिकाः विद्वान परीक्षक गुण श्रुतं बुद्धिः स्मृतिदाक्षः धृतिहितं निषेवनं वाग्विशुद्धिः शमो धैर्यम् आश्रयन्ति परीक्षकं लौकिकं नाश्रयत्येते गुणः मोहरजः श्रितं तन्मूला बहवो यान्ति रोगाः शारीरमानसा प्रज्ञा अपराध से विषय आसक्ति प्रज्ञापराधात् अहितानर्थान् पंच निषेवते संधारयति वेगांश्च सेवते साहसानि च आहारसंभवं वस्तु रोगाश्च आहारसंभवाः हिताहितविशेषांश्च विशेषः सुखदुःखयोः रसादिरोग चिकित्सासूत्र रसजानां विकाराणां सर्वं लङ्घनम् औषधं विविधशोणितिके अध्याये रिक्तजानां भिषग्जितं मांसजानां तु संशुद्धि शस्त्रक्षाराग्निकर्मचः अष्टोनिन्दिके अध्याये मेदोजानां चिकित्सितम् अस्थ्याश्रयाणां व्याधीनां पञ्चकर्माणि भेषजं बस्तय क्षीरसर्पिषिः तिक्तकोपहितानि च मज्ज शुक्रसमुत्थान औषधं स्वादुतिक्तकम् अन्नं व्यायामो शुद्धि काले च मात्रया चरक सूत्रस्थान 29 दश प्राणायतीय अध्याय दश प्राणयातन दश ही आयातन अन्याहु प्राणायेषु प्रतिष्ठिताः शंखौ मर्मत्रयं कंठो रक्त शुक्र उजसी गुदम प्राणभिसर्वैद्य तानि इंद्रियाणि विज्ञानं चेतसा हेतुमामयान् जानीते यः स वै विद्वान् प्राणभिसर उच्यते ये तु शास्त्रविदो दक्षाः शुचयः कर्म कोविदाः जितहस्ता जितात्मानः तेभ्यो नित्यं कृतं नमः चरक सूत्रस्थान 30 अर्थे दश महामूलीय अध्याय अर्थे दश महामूला महासमासक्ता महाफलाः महच्च अर्थश्च हृदयं पर्यायैः उच्यते बुधेः हृदय महत्व षडंगम अंगम विज्ञानम इंद्रियाण्यर्थपंचकम् आत्मा च सगुणश्चेत चिन्त्यं च हृदि संश्रितम् ओज महत्व यत् सारमादौ गर्भस्य यत्तद्गर्भरसादृशः संवर्तमानं हृदयं समाविशति यत् पुरा
यस्य नाशास्तु नाशोऽस्ति धारी यदृदया श्रुतं यत् शरीरस्नेहः प्राणा यत्र प्रतिष्ठिता धाम्नाद्धमन्यः श्रवणात् श्रोतांसि शरणात् शिरः हृदयरक्षन् तन्महत्ता महामूला तच्च ओज परिरक्षता परिहार्या विशेषेण मनसो दुःखहेतवः अहिंसादिश्रेष्ठता तत्र अहिंसां प्राणिनां प्राणवर्धनानाम् उत्कृष्टतमं वीर्यं बलवर्धनानां विद्यां ब्रूहणानाम् इन्द्रियजयोनन्दनानां तत्त्वावबोधो हर्षणानां ब्रह्मचर्यम् अयनानाम् इति। धन्यवाद।